प्रतिष्ठितो वरदो भवान् श्रीमन् सत्यनारायणाय नमः। येषुवासनं पादासनं समर्पयामि पूजकर पादयोपाद्यं नमः। हस्तयोर्गन्ध स्वाहा मुखे माचमनियं स्वाहा सर्वाङ्गगणपते स्नानियं बहुसात् चित्रत्वलागन्दुके सातुङ्गभद्रा सरस्वती स्नानम् ईश्वरः स्नानानन्तरं पञ्चामृतेन स्नानं पयः पृथिव्यां पय औषधेषु पयदित्यन्तरिक्षपयोधा पयस्पदे प्रतिसन्तु मह्यम्मान् पञ्चामृतस्नानं पुनः शुद्धोदकेन स्नानं ततपस्थोपवस्त्रं समर्पयामि वस्त्रोपस्त्रान्त्याचमनीयं यज्ञोपवीतं नमनमभीषद्भिर्युक्तं त्रिगुणं देवतामय उपवीतमया दत्तं गृहाणं परमेश्वरः यज्ञोपवीतमाचमनीयं स्वधा ततो गन्धो सिन्दूरपुष्पभ्यां पुजाजः चन्दनं रोचनं चैव कुङ्कुमं केसरं दधा विलेपयामि भूनाथ गृहाणं परमेश्वरः गन्धसिन्दूरपुष्पभ्यं पुजाजः ॐ नमो आवरणगदाभ्यो नमः।